याशाष्टकम् सुभक्षोजकुम्बां सुधापूर्णकुम्बां प्रसादावलम्बां प्रपुण्यावलम्बांन्दुर्बिम्बां सदा नोष्टबिम्बां भजेशारलाम्बा संवलम्बा क्षे दयाद्राम करे ज्ञान मुद्रा कलानिद्रा कलापै सुभद्रा पुस्त्री विनिद्रा पुस्तुंग भद्रा भजेशारदाबा अजस्र मदंबा लामां फालां लसद्गानलोलां स्वभक्तै कपालां यश्रीकपोलां करैः पक्षमालां कनकपत्रलोलां भजेशारदाम्बा अजस्रमदम्बा श्रीमन्तवेणीं दृशानिर्जितैणीं रमत्कीरवाणीं नमद्वज्रपाणिं सुधामन्तराशं मुदा चिन्त्यवेणीं भजे शारदाम्बां सुशान्तां सुदेहां धृगन्ते कचान्तां लसत्सल्लताङ्गीं मनन्तामचिन्त्यां स्मृतां तापस्यै सर्गः पूर्वस्थितां तां भजे शारदाम्बां अजसम्मदम्बां गेत्तुरङ्गे

भजन् मानसाम्भोज सुभ्रान्तभृङ्गिं निजस्तोत्रसङ्गीतनृत्यप्रभाङ्गीं भजे शारदाम्बाम् अजस्रं मदम्बां भवभोजनेत्रायसंपूज्यमानां लसन्महासप्रभाव चलाचञ्चलाचारुताटं ककर्णां भजे शारदाम्बां अजस्रं मदम्बां भजे शारदाम्बां अजस्रं मदम्बां भजे शारदाम्बां अजस्रं मदम्बा इति श्रीशारदाभुजङ्गस्तोत्रं समर्पयामि